नमो भगवते वासुदेवाय। चतुर्थः स्कन्धः अथैकत्रिंशोऽध्यायः। मैत्रेय उवाच तत उत्पन्नविज्ञाना आस्वधोक्षजभासितं स्मरन्त आत्मजे भार्यां विसृज्य प्राव्रजन् गृहात्। दीक्षिता ब्रह्मसत्रेण सर्वभूतात्ममेधसा प्रतीच्यां दिशि वेलायां सिद्धो भूद्यत्र जाजलिः। तान्निर्जितप्राणमनोवचो दृशो जितासनान् शान्तसमानविग्रहान्। परे मले ब्रह्मणि योजितात्मनः सुरासुरेड्यो ददृशे स्म नारदः। तमागतं त उत्थाय प्रणिपत्याभिनन्द्य च पूजयित्वा यथादेशं सुखासीनमथाब्रुवन्। प्रचेतस ऊचुः स्वागतं ते सुरर्षेद्य दिष्ट्या नो दर्शनं गतः। तव चङ्क्रमणं ब्रह्मन् न भयाय यथा रवेः। यदादिष्टं भगवता शिवेनाधोक्षजेन च तद्गृहेषु प्रसक्तानां प्रायशः क्षपितं प्रभो। तन्नः प्रद्योतयाध्यात्म ज्ञानं तत्त्वार्थदर्शनं येनाञ्जसा तरिष्यामो दुस्तरं भवसागरम्। मैत्रेय उवाच इति प्रचेतसां पृष्टो भगवान्नारदो मुनिः। भगवत्युत्तमश्लोक आविष्टात्मा ब्रवीन्नृपान्। नारद उवाच तज्जन्मतानि कर्माणि तदायुस्तन्मनोवचः। नृणां येनेह विश्वात्मा सेव्यते हरिरीश्वरः। किं जन्मभिस्त्रिभिर्वेह शौक्लसावित्रयाज्ञिकैः। कर्मभिर्वा त्रयी प्रोक्तैः पुंसोऽपि विबुधायुषा। श्रुतेन तपसा वा किं वचोभिश्चित्तवृत्तिभिः। बुद्ध्या वा किं निपुणया बलेनेन्द्रियराधसा। किं वा योगेन साङ्ख्येन न्यासस्वाध्याययोरपि। किं वा श्रेयोभिरन्यैश्च न यत्रात्मप्रदो हरिः। श्रेयसामपि सर्वेषामात्मा ह्यवधिरर्थतः। सर्वेषामपि भूतानां हरिरात्मात्मदः प्रियः। यथा तरोर्मूलनिषेचनेन तृप्यन्ति तत्स्कन्धभुजोपशाखाः। प्राणोपहाराच्च यथेन्द्रियाणां तथैव सर्वार्हणमच्युतेज्या। यथैव सूर्यात् प्रभवन्ति वारः पुनश्च तस्मिन् प्रविशन्ति काले। भूतानि भूमौ स्थिरजङ्गमानि
तथा हरावेव गुणप्रवाहः। एतत्पदं तज्जगदात्मनः परं सकृद्विभातं सवितुर्यथा प्रभा। यथा शवो जाग्रत्सुप्तशक्तयो द्रव्यक्रियाज्ञानभिदाभ्रमात्ययः। यथा नभस्य भ्रतमः प्रकाशा भवन्ति भूपा न भवन्त्यनुक्रमात्। एवं परे ब्रह्मणि शक्तयस्त्वमु रजस्तमः सत्त्वमिति प्रवाहः। तेनैकमात्मानमशेषदेहिनां कालं प्रधानं पुरुषं परेशं स्वतेजसा ध्वस्तगुणप्रवाह मात्मैकभावेन भजध्वमद्धा। दयया सर्वभूतेषु सन्तुष्ट्या येन केन वा सर्वेन्द्रियोपशान्त्या च तुष्यत्याशु जनार्दनः। अपहत सकलैषणामलात्मा न्यविरतमेधितभावनोपहूतः। निजजनवशगात्वमात्मनो यन् न सरति छिद्रवदक्षरः सतां हि। न भजति कुमनीषिणां सयुज्यां हरिरधनात्मधनप्रियो रसज्ञः। श्रुतधनकुलकर्मणामदैर्ये विदधति पापमकिञ्चनेषु सत्सु। श्रियमनुचरतीं तदर्थिनश्च द्विपदपतीन् विबुधांश्च यत्स्वपूर्णः। न भजति निजभृत्यवर्गतन्त्रः कथममुमुद्विसृजेत् पुमान् कृतज्ञः। मैत्रेय उवाच इति प्रचेतसो राजन् नन्याश्च भगवत्कथाः श्रावयित्वा ब्रह्मलोकं ययौ स्वयंभुवो मुनिः। तेऽपि तन्मुखनिर्यातं यशो लोकमलापहं हरेर्निशम्य तत्पादं ध्यायन्तस्तद्गतिं ययुः। एतत्ते विहितं क्षत्तर्यन्मां त्वं परिपृष्टवान् प्रचेतसां नारदस्य संवादं हरिकीर्तनं। श्रीशुक उवाच य एष उत्तानपदो मानवस्यानुवर्णितः वंशः प्रियव्रतस्यापि निबोध नृपसत्तम। यो नारदादात्मविद्यामधिगम्य पुनर्महीं भुक्त्वा विभज्य पुत्रेभ्य ऐश्वरं समगात्पदम्। इमां तु कौसारविणोपवर्णितां क्षत्तानिशम्याजितवादसत्कथां प्रवृद्धभावो श्रुकलाकुलो मुनिर्दधारमूर्ध्ना चरणं हृदा हरेः। विदुर उवाच सोऽयमद्य महायोगिन् भवता करुणात्मना दर्शितस्तमसः पारो
यत्रा किंचन गो हरिः। श्रीशुक उवाच इत्यानम्यतमामन्त्र्य विदुरो गजसाह्वयं स्वानां दिदिक्षुः प्रययौ ज्ञातीनां निर्वृताशयः। एतद्यः शृणुयाद् राजन् राज्ञां हर्यर्पितात्मनाम् आयुर्धनं यशः स्वस्ति गतिमैश्वर्यमाप्नुयात्। ओम जय जय श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां चतुर्थस्कन्धे प्रचेतसोपाख्यानं नामैकत्रिंशोऽध्यायः। श्रीकृष्णार्पणमस्तु। इति चतुर्थः स्कन्धः समाप्तः। हरिः ओम तत्सत्।